ॐ नमो भगवते पुरुषोत्तमाय। ॐ श्री परमात्मने नमः। अथ श्री विष्णु दिव्य सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां मादिभूताय भुभ्रुते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभासत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकपरायणं स्तुवन्तः ककर्मर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सात्वतत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुव नमस्यश्च जजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतद्भवद्भवं। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाख्यं स्तवैरर्चैर्नरः सदा। परमञ्जु महत्तेजः परमञ्जु महत्तपः परमञ्जु महद्ब्रह्म परमञ्जु परायणम्। पवित्राणं पवित्रं जो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां जो व्ययपिता। यतः सर्वाणि भूतानि भवत्यादि जुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। जाने नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषि छंदादि। ॐ अस्य श्री विष्णोः दिव्य सहस्रनाम स्तोत्र मंत्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः श्री वासुदेव परमात्मा देवता अमृतांशुद्भवो भानुरिति बीजम् देवकी नंदन सृष्टेति शक्तिः उद्भवो ख्यवणो देव इति परमो मंत्रः। शंख भ्रूनंदके चक्रेते कीलकम्। शार्ङ्गधन्वा गदाधर इत्यस्त्रम्। त्रिसामा सामग सामेति कवचम्। रथाङ्गपाणिरक्षभ्य इत्यायुधम्। श्रीवासुदेव जगन्नाथ देवस्य प्रीतये सहस्रनामस्तोत्रपठने विनियोगः। ऋष्यादिन्यासः। ॐ शिरसि श्री वेदव्यास ऋषये नमः। मुखे अनुष्टुप् छन्दसे नमः। हृदये श्री कृष्ण परमात्मा देवताय नमः। गुह्ये अमृतांशुद्भवो भानुरिति बीजाय नमः। पादयो देवकी नन्दन स्रष्टेति शक्तये नमः। सर्वांगे शङ्खभ्रुनन्दके चक्रेति कीलकाय नमः। करसम्पुटे सार्ङ्गधन्वा गदाधर इत्यास्त्राय नमः। श्री विष्णुः प्रीत्यर्थे पाठे विनियोगः। इति ऋष्यादिन्यासः। करन्यासः। ॐ विश्वं विष्णुर्वषट्कारः इत्यङ्गुष्ठाभ्यां नमः। अमृतांशुद्भावो भानुरिते तर्जनीभ्यां स्वाहा। ब्रह्मण्यो ब्रह्मकृद् ब्रह्मेति मध्यमाभ्यां वषट्। सुवर्णबिन्दुराख्येभ्यः इति अनामिकाभ्यां हुम्। आदित्यः ज्योतिरादित्यः इति कनिष्ठाभ्यां वौषट्। सार्ङ्गधन्वा गदाधरः करतलकर पृष्ठाभ्यां फट इति करन्यासः। अङ्गन्यासः। ॐ विश्वं विष्णुर्वषट्कारः इति हृदयाय नमः। अमृतांशुद्भावो भानुरिते शिरसे स्वाहा। ब्रह्मण्यो ब्रह्मकृद् ब्रह्मेति शिखायै वषट्। सुवर्णबिन्दुराख्येभ्यः इति कवचाय हुं। आदित्यः ज्योतिरादित्यः इति नेत्रत्रयाय वौषट्। सार्ङ्गधन्वा गदाधरः इत्यस्त्राय फट इति हृदयादिन्यासः। अथ ध्यानम्। ॐ क्षीरदन्वत्प्रदेशे शुचिमणिविलसत् सैकते मौक्तिकाना माळाकप्तास्थनस्थं स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः र्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिपरिचितैर्मुक्तपीयूषवर्षैरानन्दिनः पुनीया दरिनलिनगदा कम्बुपाणिर्मुकुन्दः कम्बुपाणिर्मुकुन्दः। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं जोगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। सर्वलोकैकनाथं मेघश्यामपीत कौशेयवासं श्रीवत्साङ्क कौस्तुभोद्भासिताङ्गं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्क कौस्तुभोद्भासिताङ्गं पुण्यपेतं पुण्डरीकायताक्षं वन्दे विष्णु सर्वलोकैकनाथं वन्दे विष्णु सर्वलोकैकनाथं वन्दे विष्णु सर्वलोकैकनाथम्। ॐ श्रियाश्लिष्टं चतुर्बाहुं चतुर्वर्गफलप्रदं ध्याये नीलोत्पलं श्यामं पद्माक्षं पीतवाससं। उर्नेद्रनीलो पळनीलकान्ति पीताम्बर कौस्तयकण्ठभूषः। उर्नेद्रनीलो पळनीलकान्ति पीताम्बर कौस्तयकण्ठभूषः। राजीवपत्रा यतचारुनेत्रः ध्येयश्चिरं वेणुधरो मुरारिः। ध्येयश्चिरं वेणुधरो मुरारी। ध्येयश्चिरं वेणुधरो मुरारी। अथ सहस्रनामस्तोत्रम्। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत प्रभुः। भूतकृद्भूतबुद्भावो भूतात्मा भूतभावनः। पूतात्मा परमात्मा च मुक्तानां परमां गतिः। अव्ययः पुरुषः साखे क्षेत्रज्ञक्षर एव च। योग योगविदां नेता प्रधानः पुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः। संभवो भावनो भर्ता प्रभवः प्रभुरेश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराख्यो महास्वनः। अनादि निधनो धाता वेधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्तविष्ठः स्तविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताख्यः प्रतर्धनः। प्रभूतस्त्रेककुद्धाम पवित्रं मङ्गलं परं। एषानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भभूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमे धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शरम विश्यरेतः प्रजाभवः। अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमय्यात्मा सर्वयोगविनिस्मृतः। वशुर्वशुमनः सत्यः समात्मा सम्मितः समः। अमोघः पुण्डरीकाख्यो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वजोनिः शुचिस्रवः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपः। सर्वगः सर्वविद् भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविद्यपङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूह चतुर्द्रंष्ट्र चतुर्भुजः। भ्राजिष्णुर्भोजनं भुक्ता सहिष्णुर्जगदादिजः। अनाघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशु रमोघः शुचिरुर्जितः। अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः। वेद्यो वेद्यः सदा योगी वीरहा माधवो मधुः। अतीन्द्रियो महामायो महुश्चाहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमान् मेयात्मा महादृध्रुक्। महेश्वासो महीर्भर्ता श्रीनिवासः सतांगतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदांपतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः संधाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो अनिमिषो स्रगवे वाचस्पतेरुधारधिः। अग्रणीर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राख्य सहस्रपात्। आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः। अह संवर्तको बह्नि रणीलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नो नारायणो नरः। असंख्येय प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुज दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः सेपिविष्टः प्रकाशनः। ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः। रुद्धः स्पष्टाक्षरो मन्त्र चन्द्रासुर्भास्करद्युतिः। अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यधर्म पराक्रमः। भूतभव्य भवन्नाथः पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभु। जुगादिकृत् जुगावर्तो नैकमायो महासनः। अदृश्य व्यक्तरूपश्च सहस्रजिदनन्तजेत्। इष्टो विशिष्टः शिष्टेष्टः शिखण्डे नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुज। अपाङ्निधेरधिष्ठानमप्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्धधरो धुर्ज्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानु रादिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः शतावर्तः पद्मे पद्मनिभीक्षणः। पद्मो नाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत्। महर्देरुद्धब्रूधात्मा महाख्यो गरुडध्वजः। अतुलः शरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरो सः। महीधारो महाभागो वेगवानमिताशनः। उद्भवः ख्यवनो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुह। व्यवसायो व्यवस्थानः संस्थानः स्थानदध्रुवः। पररधे परमस्पष्टः स्तुष्टः पुष्टः सुवेक्षणः। रामो विराम विरतो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठे परिग्रह। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्विरिणः स्तविष्टो भूर्धर्मजोपो महामखः। नक्षत्रनिमिनक्षत्रे क्षमः ख्यामः समेहनः। यज्ञायुज्यो महेज्यश्च क्रतुः सत्रं शताङ्गतिः। सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहारो जितक्रोधो वीरबाहुर्विदारणः। स्वपनः स्ववशो व्यापी नैकात्मा नैककर्मकृत्। वश्चरो वश्चलो वश्चे रत्नगर्भो धनेश्वरः। धर्मकुप् धर्मकृत् धर्मी सत्सत्क्षरमाक्षरम्। अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तेनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गुप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भुक्ता कपीन्द्रो भूरिदाक्षिणः। सोमपो मृतपः सोमः पुरुजेत् पुरुषोत्तमः। विनायो जयः सत्यसन्धो दासारः सात्वतां पतिः। जीवो विनयिता साखे मुकुन्दो अमितविक्रमः। अम्भो निधिरनन्तात्मा महोदधिशयन्तकः। अजो महारः सौभाव्यो जेतामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनी पतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तक्रोध। महावराहो गोविन्दः सुषेणः कनकाङ्गदे। गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः। वेदः स्वङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः। वरुणोर्वारुणो वृक्षः पुष्कराक्षो महामनः। भगवान् भगहानन्दे वनमाळे हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधन्वा खण्डपरशोर्दारुणो द्रविणप्रदः। दिवः स्पृक् सर्वदृग्व्यासो वाचस्पतेरजो निजः। त्रिसामा सामगः साम निर्वाणं भेषजं भिषक्। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम्। शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुबळेशय। गोहितो गोपतिर्गुप्ता वृषभाख्यो वृषप्रियः। अनिवर्ते निवृतात्मा संक्षेप्ता क्षेमकृच्छिवः। श्रीवत्स वक्ष्यः श्रीवासः श्रीपतिः श्रीमताम्बरः। श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः। स्वक्षः सङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः। ओदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः। भूषयो भूषणो भूतेर्विशोकः शोकनाशनः। अर्चिस्मानरचितः कुम्भो विशुधात्मा विशोधनः। अनिरुद्ध प्रतेरर्थः प्रद्युम्नमितविक्रमः। कालनेमि निहावीरः शौरिः सूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामीकान्तः कृतागमः। अनिर्देश्य वपुर्विष्णु वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्मा ब्रह्मविवर्धनः। ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महाजज्वा महाजज्ञो महाहविः। स्तव्यः स्तव प्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः। पूर्णः पुरयिता पुण्यः पुण्यकीर्तिरणामयः। मनोजावस्तीर्थकारो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमना हविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। शूरसेनो जदुः श्रेष्ठोः सन्निवासः सुजामुनः। भूतावासो वासुदेवः सर्वासो निलयो नळः। दर्पः दर्पदो दृप्तो दुर्धोरोथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः। एको नैकः सबः कः किं यत्पदमनुमोत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णो वर्णो हेमाङ्गो वराङ्गश्चन्दनागदे। वेरहा विषमः शून्यो घृताश्चेरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकध्रुक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो ब्रूषो द्युतिधरः सर्वशस्त्रभृताङ्बरः। प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदो विवेकपात्। समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दूरावासो दुरारिहा। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्कुबाजसनः शृङ्गी जयन्तः सर्वबीजयी। सुवर्णबिन्दुराख्यभ्यो सर्वभागेश्वरेश्वरः। महाह्रादो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः परजन्यः पावनो निलः। अमृतांस्वमृतः वपुः सर्वज्ञ सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजे शत्रुतापनः। न्यग्रुध उदुम्बर स्वत्थ चाणुरन्ध्रः निषोदनः। सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः। अमूर्तेरणघोचिन्त्यो भयकृद्भयनाशनः। अणुब्रूहात् कृशः स्थूलो गुणभृन्निर्गुणो महान्। अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः। भारभृत्कथितो जोगी जोगिशः सर्वकामदः। आश्रमः श्रमणः ख्यामः सुपर्णो वायुवाहन। धनुर्धारो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसाहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियारोहो प्रियकृत्प्रतिवर्धनः। विहाय सगतिर्ज्योतेः सुरुचिर्हृद्भुग्विभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हृद्भुग्भुक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामरसे लोकाधिष्ठानमद्भुतः। सनात सनातनतमः। कपिलः कपिरप्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। औरन्ध्रः कुण्डले चक्रे विक्रमयुर्जितशासनः। शब्दातेगः शब्दशः शिशिरः सर्वरेकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः। विद्वित्तमो वीतभय्यः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतेः पुण्यो दुःस्वप्रणाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपनन्तश्रीर्जितमन्योर्भयापः। चतुरस्रो गभीरात्मा वेदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जनजनमादेर् भीमो भीम पराक्रमः। आधार निलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः शतपथाचारः प्राणदः प्रणवः पणः। प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यो जरातिगः। भूर्भुवः स्वस्तुरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्जज्वा यज्ञाज्ञो यज्ञवाहनः। यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः। यज्ञात्कृत यज्ञगुह्य मन्नमन्नाद एव च। आत्मजोनिः स्वयं जातो वैखानः सामगायनः। देवके नन्दनः स्रष्टा खेतिसः पापनाशनः। शङ्खभ्रूनन्दके चक्री सार्ङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षुभ्यः सर्वप्रहरणायुधः। सर्वप्रहरणायुध ॐ नमः। सर्वप्रहरणायुध ॐ नमः इति सहस्रनामस्तोत्रमाहात्म्य। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रदिव्यानां मशेषेण प्रकीर्तितम्। जयिदं शृणुया नित्यं जश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् स्वमुत्रेह च मानवः। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्म मर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजा। भक्तिमान जः सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। जसः प्राप्नोति विपुलं ज्ञान्ति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोतनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्य रोगद्वितिमान् बलरूपगुणान्वितः। रोगार्तमुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापनापदः। दुर्गाण्यतितरत्यासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेव श्रेयो मर्त्यो वासुदेव परायणः। सर्वपाप विशुद्धात्मा जाति ब्रह्म सनातनं। न वासुदेव भक्तानां मशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते। इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्म सुख क्षान्ति श्रीधृति स्मृति कीर्तिभिः। न क्रोध न च माश्चर्यं न लोभ नाशुभः मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौः सचन्द्रार्कनक्षत्रा खं दिशो भूर्महोदधि वासुदेवस्य विरजेण विधृतानि महात्मनः। ससुरासुरगन्धर्वं सजक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरं। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजबलं धृतिः वासुदेवात्मकान्याहु क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमनमाचारः प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवं। योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात्। एक विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिंलोकान् वाप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति जे पुष्कराख्यं नन्ते जान्ति पराभवं। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोप कुमाराय गोविन्दाय नमो नमः। नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ तस्यदेते श्री महाभारते शतसहस्र संहितायां वयासिक्यां शान्ति पर्वणि दान धर्मानुशासने भीष्म युधिष्ठिर संवादे श्री विष्णुर्नाम सहस्रं संपूर्णम्। हरि ओं पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। शान्तिः शान्तिः शान्तिः।